गणेशपुराणं क्रीडाखण्ड एकविंशोऽध्यायः राक्षसी भ्रमर्यार्वदः। क उवाच शृणु द्विज महाश्चर्यं कथ्यमाणं मया तव विनायकस्य चरितं सर्वपापहरं नृणाम्। अम्भासुरस्य यो मूर्धा स गतो निजमन्दिरं भ्रमराय निरैक्षिष्ट सखी सा तां न्यबोधयत्। प्रसुप्तां काञ्चने तप्ते सोत्तायाङ्गणमायया पौत्रं शिरो निरीक्ष्यैव मूर्छिता पतिता भुवि। निघ्नति निजवक्षसा कराभ्यां शोकनिर्भरा निपपद्भूषणा खिन्ना नागामृष्टेव पद्मिनी विभिन्नवलया छिन्न कूर्पासा तनो मध्यमा दृश्ये महद्गात्रा लुण्ठति भुवि विह्वला निषिध्यमाना सखिभिर्भ्रातृभिः स्वजनैरपि त्रिमुहूर्ते प्रबुद्धा सा किञ्चिद्वक्तुं प्रचक्रमे। उत्थाय च कराभ्यां तु निजघान पुनः शिरः भ्रमर्युवाच येनेयं पृथिवी सर्वा त्रासिता सामरावती मूर्ध्ना सहस्रं शेषस्य भ्रूकटाक्षेन कम्पितं येन राज्येऽभिषिक्तौ तौ देवान्तक नरान्तक यस्य क्ष्वेडितमात्रेण रोदसी कम्पिता भृशं स कथं पतितः कुत्र निहतः केन वा सुतः। यं दृष्ट्वा कम्पितः कालः स कथं निधनं गतः एवमाक्रन्दति दीना विवत्स एव पयस्विनी। एवं विलपतिं तां तु न्यषेधयत् सखीजनः न दृष्ट्वा सखी केनापि मृतेन सह वै मृतिः। अतिशोकेन शोकोऽग्न्यः प्राप्यते मूढजन्तुभिः यदि स्नेहेन पुत्रत्वं शोचसेऽस्य हितं कुरु। चारान् प्रेषय वृत्तान्त ग्रहणायास्य सर्वतः दह्यतामस्तको मन्त्रैरेवमस्य हितं कुरु। सुहृदामश्रुपतितं प्रेतस्य तन्मुखे पतेत् दहत्येनं न तत्याज्यम् इत्याहुः परमर्षयः। एवमाकर्ण्य तद्वाक्यं सोवाच तां सखीमृष अयं मूर्ध्ना महाभागे स्थाप्यतां यत्नतः सखी। आनयिष्येदि ते पुत्रमस्तकं सह तेन च दाहयिष्यामि यतं तस्मात् स्थाप्यतां तैलमध्यतः। सा राक्षसी राक्षसवर्ययुक्ता समाययौ राजपुरीं निहन्तुं विनायकं तं निजरोपगोपिनी पतङ्गपत्रीव धनञ्जयान्तिकम्। आगतादितिरूपेण भासयन्ती दिशो दश अतिलावण्यनिलया सर्वालङ्कारशोभिनी।
दाडिमी बीजदशन बिम्बोष्टी तनो मध्यमा विलसत्पद्मनयना मुक्तादामलसत्कुच वीरामुमोहिरे दृष्ट्वा तादृशीं नृपसत्मगां मनसा कामयन्ति स्म यदा लिङ्गनचुम्बने तर्कयामासुरपरे रम्भा किं नु तिलोत्तमा मेनका वा घृता चीव नागी यक्षी शिवाणु किम् उर्वशी वा रतिराज्ञी कश्यपस्यादितिर्नु किम् ज्ञात्वा तु राजपत्नीं तां प्रणनामादितिं मुदा पूजयामास सौभाग्य द्रव्यैर्भूषां शुकादिभिः उवाच च सुचार्वङ्गी प्रेम गदया गिरा महाभाग्येन दृष्टासि त्वं देव जननी मया विनायक प्रसादेन क्वान्यथा दर्शनं तव राज्ञीमेवं ब्रुवन्तीं तु साश्रुकण्ठा बधद्वचः अदितिर्वाच मम बालो बहुदिनं स्थापित कुत्र वर्तते अत्युत्कण्ठतया शुभ्रू दर्शनार्थमिहागता स्त्रीणां स्वभावं जानासि मायाव्याकुलचेतसा शोकसन्तप्तगात्राहं तमालिङ्गामि चार्भकम् तत्संसर्ग सुशीताङ्गी प्राप्स्ये सन्तोषमुत्तमम् इति तद्वचनं श्रुत्वा सादरासा स सम्भ्रमा गवेषितुं तु तं बालं राज्ञी दूता न चोदयत् अन्ये चक्युः काशीराजं कश्यपस्त्रियमागतां सस्नात्वा गृहमागत्य तां दृष्ट्वा हर्षमापः तां प्रणम्य महाभक्त्या प्रोचे बद्धाञ्जलिर्नृपः मे राज्यं जन्म पितरो धनं दृष्टे श्रुतं तपः दृष्ट्वा शक्तिर्देवमाता जगज्जननकारिणी न शक्तिर्वर्तते सम्यक् वर्णितुं ते गुणान् मम बालो विनायकस्तेयं शक्रादधिकविक्रमः अबधानान्यनेकानि कृतानि बहुधासुरैः अशक्यानि मया वक्तुं रक्षसां निधनानि च तस्यापि वर्णितुं नास्ति गुणानां शक्तिरल्पिका विश्राम्यतां क्षणं मातर्मम भाग्यं महत्तरम् पदनेन हता माया बलमाश्रित्य दानवाः अपरीक्षितेन वपुषा बालस्ते वसते सुखम् त्वं किमर्थं मिहायाता याता चेत् स्थीयतां क्षणम् निवृत्तेऽस्मिन् विवाहे तु प्रापयिष्ये उभावपि सोवाच किमिदं भाषसे राजन् वियोगादस्य मे भवत् महान् खेदो न च सुखं लेभे क्वापीह किञ्चन कवच एवं वदत्यां तस्यां स आगतोऽसौ विनायकः प्रेषितो बालकैः सर्वैरागता जननी तव सा लिलिङ्ग ततो बालं अश्रुपूर्णामुदा जगो
चिरकालं स्थितोऽस्यत्र मां विहायाति निष्ठुर त्वद्वियोगेन सन्तप्ता गता सर्वं विहाय च जीविताशां परित्यज्य त्वदर्थे तप आचरम् अतिक्लेशेन लब्धोऽसि तान् क्लेशान् वेत्ति चेश्वरः विना त्वया क्षणो मेतो युगकल्पसमोऽभवत् एवं लाघववाक्यास दुष्टभावेन भामिनी अतिप्रेम बलात्सातं कटिदेशे दधारः सोऽपि तच्चेष्टितं ज्ञात्वा कस्तस्य परिचिन्तयन् मूढाभिः सन्धिस्तां प्रोचे पूर्वं किं मे त्वया हृतम् एवं तस्मिन् ब्रुवत्येव लड्डुकं सा ततो ददा अत्तेऽस्मिन् पुनरन्यं सा महाविषयो तं ददा अत्तेऽस्मिन् पुनरन्यं स ययाचे लड्डुकं बलात् काशीराजश्च पत्नी च प्रार्थयामास तुस्तदा उत्तिष्ठोत्तिष्ठमात्तस्त्वं सबाला भोजनं कुरु यावत् उत्तिष्ठते सा तु तावत् वृद्धार्भक्येन सा गिरीन्द्रसारवपुषा सा ततो विह्वलाभवत् मुञ्चेति तं प्राह माताहं तव बालक बहुकालेन द्रष्टुं त्वाम् आगता स्नेहपाशतः कथं चूर्णयितुं मां त्वम् उद्यतोऽसि गिरिर्यथा कराभ्यां नुनुदे सा तं तावन्निद्रां ययोचसः प्रसार्य चरणौ हस्तौ श्वासोच्छ्वासपरायणः इति राजा न्यषेधत्तां विह्वलां भारपीडितां मानेद्राभङ्गमस्याशो कुरु त्वं जननी सती उद्धर्तुं बालकं केचिच्चक्रुः करुणयामणः उत्थापितुं चालितुं वा सर्वे नाशक्नुवंस्तदा प्रार्थयामासुरपरे बालं राजीवलोचनम् अनुक्रोशं कुरु शिशो जननी ते मरिष्यति चालयामास चरणौ हस्ते सात्तशिरोधराम् किमिदं क्रियते बाल पितरं किं वदिष्यसि एवं वदत्सु लोकेषु सामृतात् निशाचरी दशयोजनदेहेन व्यापितं भूतलं तया पलायन पराके चेत् तां दृष्ट्वा ते भयानकां ययुकेचिच्च तां द्रष्टुं विचित्रजनवृत्तयः राजा च विस्मितस्तत्र जनः सर्वे विलोक्यताम् कथं कपटरूपेयम् आगता बालघातिनी ऋषिपत्नी स्वरूपेण ज्ञाता न राक्षसीति च अत्यद्भुतं ज्ञानमस्य सामर्थ्यं च विलोकितम् इति ब्रुवाणास्तु नरास्तत्समीपम् उदाययोः बालमुत्थाप्य तस्यास्तु पुष्पभारसमं जगुः अपनेयेति तेऽप्याहुर्दुष्टा दुष्टस्वरूपिणी परस्यानिष्टमिच्छेद्यः स एव निधनं व्रजेत् तुष्टुव परिपूज्यैनं काशीराजो जनापि ऋषयो लोकपालाश्च भक्त्या देवं विनायकम्
नात्तस्त्वमसि देवानां मनुष्योरगरक्षसाम् यक्षगन्धर्वविप्राणां गजाश्वरथपक्षिणाम् भूतभव्ये भविष्यस्य बुद्धीन्द्रियगणस्य च हर्षस्य शोकदुःखस्य सुखस्य ज्ञानमोहवो अर्थस्य कार्यजातस्य लाभहान्योस्तथैव च स्वर्गपाताललोकानां पृथिव्या जलधेरपि नक्षत्राणां ग्रहाणां च पिशाचानां च विरुधाम् वृक्षाणां सरितां पुंसां स्त्रीणां बालजनस्य च उत्पत्तिस्थितिसंहारकारिणे ते नमो नमः पशूनां पतये तुभ्यं तत्त्वज्ञानप्रदायिने नमो विष्णुस्वरूपाय नमस्ते रुद्ररूपिणे नमस्ते ब्रह्मरूपाय नमोऽनन्तस्वरूपिणे मोक्षहेतो नमस्तुभ्यं नमो विघ्नहराय ते नमो भक्तविनाशाय नमो भक्तप्रियाय च अधिदैवादिभूतात्मं स्थापत्रयहराय ते सर्वोत्पातविघाताय नमो लीलास्वरूपिणे सर्वान्तर्यामिने तुभ्यं सर्वाध्यक्षाय ते नमः अदित्य जठरोत्पन्न विनायक नमोऽस्तु ते परब्रह्मस्वरूपाय नमः कश्यपसूनवे अमेयमायान्वित विक्रमाय मायाविने मायिक मोहनाय अमेयमाया हरणाय माया महाश्रयायास्तु नमो नमस्ते एवं स्तुत्वा तु ते सर्वे ययुस्वं स्वं गृहं मुदा त्यक्त्वा तां राक्षसीं चित्वा खण्डशो दूरतः पुरात् य इदं पठते स्तोत्रं त्रिसन्ध्योत्पातनाशनम् न भवन्ति महोत्पाता विघ्नभूतभयानि च त्रिसन्ध्यं य पठेत् स्तोत्रं सर्वान् कामान् वाप्नुयात् विनायक सदा तस्य रक्षणं कुरुते नघ विनायक सदा तस्य रक्षणं कुरुते नघ इति श्रीगणेशपुराणे क्रीडाखण्डे बालचरिते राक्षसीवधो नामैकविंशतितमोऽध्यायः।